गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम समानम् उत्तरम् उत्तरम् अनन्तरवाक्यं तद् एकं मन्त्रं व्याख्याय भाष्यकारः ब्रूते अनन्तरमन्त्राणां व्याख्यानं समानम् इत्युक्ते तथैव, समानम् इत्युक्ते सेम् इति, तथैव इति। तत् प्राणेन अजिगृक्षत्, तच्चक्षुषा अजिगृक्षत्, श्रोत्रेण तत्त्वचा तन्मनसा तच्छ्रोत्रेण इत्यादि। तेन कारणव्यापारेण अन्नं ग्रहीतुम् अशक्नुवन्। तेन इत्युक्ते तत्तत् कारणेन, तत्तत् करणेन, तेन करणेन तत् अन्नं ग्रहीतुं प्रयत्य अशक्नुवन्, तद् ग्रहीतुम् अशक्नुवन् पश्चात् किमकरोत् इति अनन्तरमन्त्रेण उच्यते। तदपानेन अजिगृक्षत्। अपानमिति अपानमेव नोच्यते। अपानमित्युक्ते अन्तर्गामि मुखे अन्तर्गामि वायुः इत्येव अर्थः। मुखेन अन्तर्गच्छन्ति वायुः, अत एव तदपानेन। अपानेन इत्युक्ते मया टिप्पण्याम् उक्तं मुखेन अन्तर्गच्छता वायुना, मुखेन अन्तर्गच्छता वायुना अजिगृक्षत् ग्रहीतुमैच्छत्। मन्त्रम् अन्वयमेव पठामि, भाष्येपि विशेषो नास्ति। आदौ एतत् पठित्वा तत् अग्रे भाष्यं पठिष्यामि। तदावयत्, आवयत् इत्युक्ते ग्रहीतुं शक्तवान् इति। तदन्नम् आवयत् मीन्स् अग्रहीत् इति। प्रकोष्ठे अस्ति अग्रहीत् अशितवाञ्च, अगृह्णात् अशितवाञ्च। वै शोषणे इति वै धातु तस्य कस्य धातोः रूपमिदम् इति ज्ञातुं तत्र प्रकोष्ठे मयोक्तम् अन्वये एव वै शोषणे इति प्रथमगणस्य धातोः इत्यस्य धातोः लङ् रूपमिदम् आवयत्। वै शोषणमकरोत् इत्युक्ते आत्मनि एव प्रविलापयत् इति। आत्मन्नेव प्रविलापनम् अकरोत् इति। सैषो अन्नस्य ग्रहो यद्वायुः, अत एव यद्योऽयम् अपानो वायुः अस्ति, यद्वायुः इत्युक्ते यो वायुः अपानवायुः अस्ति, स एषः अन्नस्य ग्रहः। ग्रहः इति शब्दः ग्राहकः इत्यर्थे प्रयुक्तः। अयमन्नः ग्रहः इत्युक्ते ग्राहकः। येषु बहुषु इन्द्रियेषु को ग्रहीतुं समर्थः अभवत्? येषु बहुषु इन्द्रियेषु अन्नं ग्रहीतुं को अभवत्? अन्तर्गच्छन्ति वायुः, मुखेन अन्तर्गच्छन्ति यो वायुरस्ति, स वायुरेव ग्रहीतुं शक्तः अभवत्। एवं किल? अन्नायुर्वा एष यद्वायुः, अत एव अयं वायुः यद्वायुः मीन्स् अत यद्वायुः यो वायुः अन्नायुः, अन्नजीवनः वै उच्यते, स एष अपानवायुः। अयं वायुः अपानवायुरेव अन्नायुः इत्युक्ते अन्नजीवनः। अयम् अपानवायुरुक्ते अन्तर्गच्छन्ति वायुः मुखेन अन्तर्गच्छन्ति वायुः यो अस्ति, सः अन्नायुः उच्यते। अन्नवायुः इत्युक्ते अन्न आयुः इति अन्यः। आयुः इत्युक्ते जानासि, आयुः इति जीवनम्, आयुष् शब्दः तत् जीवनमुच्यते। अन्नायुः इत्युक्ते अन्नजीवनः। वायुः अन्नायुः तत्र रैमिङ्ग् अस्ति, पश्य, प्रास। आयुः अपानवायुः अन्नायुः इति अलङ्कारिकभाषा अस्तु। अन्नस्य ग्रहणं भाष्ये यदस्ति पश्यामः। अपानेन वायुना मुखच्छिद्रेण तत् अन्नम् अजिगृक्षत्, तत् आवयत्, तदन्नम् एवं जग्राह अशितवान्। तस्य शब्दस्य व्युत्पत्तिः तत् व्याकरणतः को धातुः इति नोच्यते।
आवयत् आवयत् इत्युक्ते तदन्नम् एवं जग्राह अशितवान् तेन स एषः अपानवायुः अन्नस्य ग्रहः अन्नग्राहकः इत्येतत् उच्यते। अन्नग्राहकः यद्वायुः यो वायुः अन्नायुः अन्नबन्धनः अन्नजीवनः इत्येतत् यद्वायुः यो वायुः अन्नायुः अस्तु अन्नजीवनः अन्नजीवनः इति प्रसिद्धः अयं वायुः इति। अस्तु अनन्तरं पश्यामि अत्र वाक्यं मन्त्रादनन्तरं सृष्टौ प्रवेशाय आत्मनश्चिन्ता इति शीर्षिका अस्ति पश्य अधः अस्ति तत् किञ्चित् परिवर्तितव्यं मन्त्रात् पूर्वम् 11 मन्त्रात् पूर्वं स ईक्षत इति आरभ्यते खलु 11 मन्त्रः तन्मन्त्रात् पूर्वं लेखितव्यम् आसीत् इयं शीर्षिका तन्मन्त्रात् पूर्वम् अत्र आगच्छेत् प्रसिद्धं स एष वायुः इत्यनन्तरमेव इदागच्छेत्। अस्तु अत्र लिखामि सृष्टौ प्रवेशाय आत्मनश्चिन्ता आदौ सृष्टिम् अकार्षीत् तत्र लोकान् लोकपालांश्च अकार्षीत् असृजत् तेषाम् अन्नमपि असृजत् तेषां अन्नात् पूर्वं किमुच्यते अशनाया पिपासे नो तेषां स्थानं दातव्यमासीत् तैः पृष्ठे स्थानं किं दत्तं मनुष्यशरीरं दत्तं मनुष्यशरीरम् इत्युक्ते विराट् शरीरमेव मनुष्यशरीरं दत्तं ततः अनन्तरम् अन्नं याचितम् अन्नं तदत्तम् अन्नं ग्रहीतुम् ऐच्छत् केन विविध इन्द्रियैः प्रयत्य अन्ततो गत्वा मुखेनैव ग्रहीतुं समर्थो अभवत् तेन किं भवति सर्वेपि मुखेनैव गृह्णन्ति इत्यर्थः। एतदनन्तरं स परमात्मा यो जगत् सृष्टवान् जगत् सृष्ट्वा कुत्र वसति जगति प्रवेशं करोति कुत्र प्रविशति इति मन्त्रे उच्यते पश्य स ईक्षत कथं इदं मद्रुते स्यादिति स ईक्षत एतदनन्तरं पुनरपि आत्मा ईक्षते कथं नु इदं मद्रुते स्यात् इदम् इत्युक्ते इदं शरीरं लोकपालं जगत्सर्वम् इदं जगत्सर्वं मद्रुते ऋते इत्युक्ते विना ऋते इति विना ऋते इति शब्दः सदा पञ्चमी विभक्त्या एव गच्छति पंचमी मद्रुते इत्युक्ते तद् मद्रुते तस्माद्रुते त्वद्रुते ऋते ज्ञानान्न मुक्तिः एवं वाक्यमस्ति ऋते ज्ञानात् ज्ञानाद्रुते ज्ञानेन विना मुक्तिर्नास्ति इत्यर्थः ज्ञानाद्रुते पंचमी विभक्त्या गच्छति अतएव मद्रुते स्यादिति मद्रुते मया विना इदं जगत् कथं स्थातुं शक्नोति इति आदौ चिन्तितवान् ऐक्षत इत्युक्ते चिन्तितवान् तर्कितवान् अनन्तरं वाक्यं स ईक्षत अन्वयं पठामि सः परमेश्वरः ईक्षत इदं पिण्डं मद्रुते कथं नु स्यात् इत्युक्ते कथं नु जीवेत् इति मद्रुते मया विना कथं नु जीवेत् इति चिन्तयित्वा पुनरपि चिन्तयति स ईक्षत कतरेण प्रपद्य इति एतत् चिन्तयित्वा पुनश्चिन्तयति कतरेण मार्गेण एतत् शरीरम् एतत् पिण्डं प्रविशानि अतः स ईक्षत अहमेतस्मिन् कतरेण मार्गेण प्रपद्यै इत्यस्य अर्थः प्रविशानि कतरेण मार्गेण अहं प्रविशानि स ईक्षत पुनरपि ईक्षत ईक्षणमित्युक्ते चिन्तनम् एवं यद् वाचा अभिव्याहृतं यत् प्राणेन अभिप्राणितं यत् चक्षुषा दृष्टं यत् श्रोत्रेण श्रुतं यदि त्वचा स्पृष्टं यदि मनसा ध्यातं यद्यपानेन अभ्यपानितं यदि शिश्नेन विसृष्टम् अत कोऽहमिति इति यदि स संगातः मद्विना वाचा एव अभिव्याहृतं मया विना एव अयं संगातः अयं पिण्डः वाचा वक्तुम् अशक्नोत्
यदि प्राणेन एव अभिप्राणितं घ्राणेन प्राणेन इत्युक्ते घ्राणेन मया विना अभिप्राणितम् इत्युक्ते आघ्राणं कृतं यदि चक्षुषा मया विना दृष्टं यदि श्रोत्रेण श्रुतं त्वचा स्पृष्टं मनसा च ध्यातं यदि अपानेन अभ्यपानितं यदि शिश्नेन विसृष्टम् अथ अहं कः इत्युक्ते मत् प्रयोजनं किम् इत्यर्थः। अथ कोऽहम् इत्युक्ते यदि मद् विना इन्द्रियैरेव द्रष्टुम् अशक्नोतु तदा मम प्रयोजनं किम्? मया किम् इत्युक्ते मत् प्रयोजनं किम् అంటే मम प्रयोजनं किम् इति स ईक्षितः इति चिन्तितवान् इति चिन्तयित्वा ममापि प्रयोजनं भवेदिति तस्य आत्मनः प्रयोजनाय किमपि करोति। किं करोति अग्रे पश्यामः। आदौ भाष्यं पठामि। स एष लोकलोकपालसङ्घातस्थितं लोकलोकपालानां सङ्घातः विराड्रूपः तस्मिन् स्थितम् अन्ननिमित्तां कृत्वा तस्मिन् स्थितिम् सङ्घातस्थितिं सङ्घासस्य स्थितिः इत्युक्ते सङ्घासस्य अवस्थानं सङ्घातः अवस्थानं कथं भवति अन्ननिमित्तेनैव तस्य अवस्थानं भवति नो चेत् विनश्यति। अवस्थानम् इत्युक्ते जीवनं विराड्रूपः अत्र व्यष्टि समष्टि उभावपि व्यष्टि च समष्ट्यौ यद्भवति तदेव व्यष्टौ अपि भवति। समष्ट्यां यद्भवति तदेव व्यष्ट्याम् अपि भवति। अतएव लोकलोकपालकसङ्घातः यो अस्ति तत् सङ्घातस्य अवस्थानम् अथवा जीवनं कथमकरोत् अन्ननिमित्तमेव जीवनम् अकरोत्। अन्ननिमित्तां स्थितिं कृत्वा भाष्यवाक्यं स एवं लोकलोकपालसङ्घातस्य स्थितिम् अन्ननिमित्तां कृत्वा अन्ननिमित्तमेव तस्य स्थितिः सदा अन्नं गृह्णीयात्। यदि अन्नं न गृह्णाति तदा जीवितुं न शक्नोति। तस्य अशनाया पिपासे अभूतम् अनेन किं ज्ञायते स संसारी इति ज्ञायते। अस्य लक्षणं संसारी इति ज्ञायते। कर्मकाण्डे अन्योपि उपयोगो भवति। अयं संसारी इति एकः ज्ञायते एकः इम्प्लिकेशन् तात्पर्यं भवति। अन्यच्च तात्पर्यं निरन्तरं स अन्नम् अश्नीत निरन्तरम् अन्नेन पोषणं कुर्यात्। यदि अन्नं न ददासि सङ्घातः न जीविष्यति अन्नेन विना न जीविष्यति। अत एव प्रतिदिनम् अन्नं दातव्यं। समष्टिजीवाय व्यष्टिसङ्घाताय समष्टिसङ्घाताय च निरन्तरम् अन्नं दद्यात् निरन्तरम् अन्नग्रहणं कुर्यात् इत्येव नियमः। अन्नेन विना न जीविष्यति म्रियते एव। अस्तु अन्ननिमित्तां कृत्वा पुरपौरतत्पालयितृस्थितिसमां स्वामीव ईक्षतः स्वामी इव अन्ननिमित्तां कं कृत्वा लोकं लोकपालानां स्थितिम् अन्ननिमित्तां कृत्वा अनन्तरं पुरपौर तत्पालयितृस्थितिसमाम्। इक ईश्वरः स्वयं केन सम्बन्धेन वर्तते? स्वयं यथा पुरस्वामी राजा पुरे सेवकमन्त्री सेनापत्यादीनां स्वकीयं स्थानं दत्वा तेभ्यो किमुच्यते जीविकां च दत्वा तेभ्यः जीविकां च दत्वा स्वयं कुत्र वसति किं करोति? स्वयं कुत्रचित् वसेत्। तत एव पुरपौर तत्पालयितृस्थितिसमां पुरस्य पौराणां च तत्पालयितृस्थितिसमं ಅಂದರೆ पुरस्य पालयितृ पौराणामपि पालयितृ पुरस्य पौराणां च पालयितृस्थितिसमां
पालयितृकः स्वयं पालयित्रोः स्थितिः इत्युक्ते एक्सिस्टेन्स् पालयितृस्थितिसमां स्वामी समां स्वामीव ईक्षितः समां किं पालयितृस्थितिसमां स्वामीव ईक्षतः ईक्षता तः विसर्ग नास्ति ईक्षता कथं नु केन स्थितिसमां किं पालयितृस्थितिसमां तत् कस्य विशेषणम् अन्ननिमित्तां विशेषणं पालयितृस्थितिसमां सत्यं तस्य अन्नदानं केन समम् अन्नदानं तत्र अन्नदानं केन समम् इत्युक्ते यथा पुरपालकः पुरस्य पौराणाम् अथवा राजा तस्य पालकः स्वामी राजा किं करोति स्वकीयपुरस्य पुराणाञ्च अन्नं दत्वा तान् यथा पालयति तथा अयं पालयितृसमः पालयितृसमां किं स्थितिं तेषां स्थितिम् अकरोत् तेषां स्थितिं तेषां लोकस्य लोकपालानां च स्थितिं कथम् अकरोत् इत्युक्ते पुरस्य पुरपालकानां च स्थितिं यथा राजा करोति तथा करोति इत्यर्थः तेन साम्यं वदति अत्र साम्यं वदति समाम् इत्युक्ते यथा राजा पुरस्य पौराणां च पालनं करोति वेतनदानेन जीविकादानेन तथा अन्नदानेन स्वामी इव स्वामी इत्युक्ते राजावत् स्वामी इव इति राजावत् एवं अन्ननिमित्तं कृत्वा जीविकां दत्वा एवम् अचिन्तयत् इति स्वामी इव एतत् सर्वं कृत्वा तत्र अल्पविरामः तत्र न भवेत् समाम् अनन्तरं न भवेत् स्वामी इव ಅಂದರೆ ಸ್ವಾಮಿ ಯಥಾ ಪುರಸ್ಯ ಪೌರಾಣಾಂ ಚ ಜೀವಿಕಾಂ ದತ್ವಾ ತಂ ಪೋಷಯತಿ ತಥೈವ ಅಯಂ ಲೋಕಶ್ಚ ಲೋಕಪಾಲಾನಾಂ ಚ ಸ್ಥಿತಿಂ ಅನ್ನನಿಮಿತ್ತಾಂ ಕೃತ್ವಾ ಅನಂತರಂ ಚಿಂತಯತಿ ಸ್ವಾಮಿ ಇವ ಚಿಂತಯತಿ ಕೃತ್ವಾ ಪಶ್ಚಾತ್ ಚಿಂತಯತಿ ಇತಿ ಪಶ್ಚಾತ್ ಶಬ್ದಃ ತತ್ರ ಪಶ್ಚಾತ್ ಭವೇದಿತಿ ಮೂಲಮಂತ್ರೆ ಅಸ್ತಿ ಕಿಂ नास्ति तत्पश्चात् एवमीक्षता कथमीक्षता कथं नु मद्रुते स्यात् इति मूलवाक्यं मंत्रस्थपदं मंत्रस्थवाक्यम् एवमस्ति कथं नु मद्रुते स्यात् तस्य व्याख्यानमिदं कथं नु ಅಂದರೆ केन प्रकारेण कथं नु इत्युक्ते केन प्रकारेण इति वितर्क कथं नु ಅಂದರೆ ಹೇಗೆ ಮಾಡ್ತಾನಪ್ಪ ಹೇಗೆ ಎಂದು इति वितर्कयन् इत्युक्ते अन्तः आत्मनि एव एवं वितर्कं करोति वितर्कम् इत्युक्ते ಊಹಾ आत्मन्येव कथं नु स्यात् ಹೇಗಾಗುತ್ತದೆ ಎಂದು ಹೇಗಾಗುತ್ತದೆ इति योचना इति चिन्तनं कथं नु केन प्रकारेण इति वितर्कनं वितर्कयति इत्युक्ते चिन्तयति आत्मन्येव इदं मद्रुते इदम् इति मया योजितं कथं नु केन प्रकारेण इति वितर्कयन् मद्रुते माम् अन्तरेण पुरस्वामिनं माम् अन्तरेण इत्युक्ते माम् इति कः अहं पुरस्वामी ईश्वरः यो जगदसृजत् तस्य स्वामी जगतः स्वामी मद्विना मया अन्तरेण माम् अन्तरेण मया विना कथं जीवितुं शक्नोति यदिदं कार्यकरणसङ्घातकार्यं वक्षमाणं कथं नु खलु मामन्तरेण स्यात् इति मामन्तरेण कथं जीवेत् कुतः सन्देहः मद्विना न जीवति इति सन्देहः किमर्थः इति पृष्टे सङ्घातानां परार्थत्वात् इति नियमो अस्ति संघातः इत्युक्ते जडरूपसंघातः चैतन्येन विना न तिष्ठति
अस्य उदाहरणं भाष्यकारैः अन्यत्र दत्तं यथा गृहं निर्मितं गृहं गृहस्वाम्यर्थमेव भवति। गृहस्वामिं विना गृहाभ्यन्तर गृहान्तर्गत विविध पदार्थाः एकत्र स्थातुं न शक्नुवन्ति। विविध अवयवाः एकत्र सम्भूय तिष्ठन्ति। यथा पुरे पौराः इत्युक्ते तत्र कार्यकर्तारः अधिकारिणः सामान्यजनाश्च। पुरजनाः कथं जीवन्ति? स्वामिनि सति पुरजनाः पौराः जीवितुं शक्नुवन्ति। अन्यच्च उदाहरणं सङ्घातस्य। अत्र देहसङ्घातः, देहेन्द्रियाणां सङ्घातः आत्मनि सत्येव भवति। इन्द्रियाणि परस्परसहकारेण कथं जीवन्ति? किमर्थं जीवन्ति? अत्र पुरस्वामी अस्ति। पुरस्वामी जीवः अस्ति। जीवार्थमेव एते परार्थाः इत्युक्ते पराधीनाः, स्वतन्त्रं स्वार्थं न जीवन्ति। देहः हस्तपादादयः स्वयं न जीवन्ति। हस्तपादादयः स्वाम्यर्थं जीवार्थमेव जीवन्ति, जीवार्थं कार्यञ्च कुर्वन्ति। इंद्रियाणि स्वाम्यर्थमेव कार्याणि कुर्वन्ति, कार्यं कुर्वन्ति। एवमेव कार्यकरणसङ्घातकार्यं किं? कार्यम् इत्युक्ते सर्वव्यवहारः, जीवनं। कार्यकरणसङ्घातस्य कार्यमित्युक्ते स्वकर्म, तस्य जीवनमेव, व्यापारः एव। कार्यकरणसङ्घातस्य व्यापारः वक्षमाणं। व्यापारं किम् इति अग्रे वक्षते। कथं नु खलु मामन्तरेण स्यात्? किं स्यात्? व्यापारः। कार्यकरणसङ्घातस्य व्यापारः मद्विना कथं स्यात्? कार्यकरणसङ्घातस्य व्यापारः इत्युक्ते जीवनमेव। कार्यकरणसङ्घातस्य व्यापारः अथवा जीवनं मद्विना कथं स्यात्? कुतो न भवेत्? मद्विना, स्वामिना विना कुतो न भवति इत्युक्ते परार्थं सत्। कार्यकरणसङ्घातः परार्थः। तत् परार्थं सत् सत् इति नपुंसकलिङ्गः। कस्य विशेषणं? कार्यमिति। कार्यकरणसङ्घातकार्यं परार्थं सत्। कार्यमिति नपुंसकम्, अत एव परार्थं सत् इत्युक्तम्। व्यापारः इति उच्यते। कार्यकरणसङ्घातव्यापारः परार्थः सन् इति वक्तव्यं भवति। अत्र कार्यकरणसङ्घातस्य व्यापारः, यदि व्यापारशब्दः पुंलिङ्गशब्दः प्रयुज्येत तदा किं भवेत्? परार्थः सन् इति वक्तव्यम्। अत्र तु नपुंसकत्वात् परार्थं सत् इति उक्तम्। कार्यकरणसङ्घातकार्यं परार्थं सत् कथं नु मद्विना भवति? मद्विना न भवति। यदि अनन्तरं पुनरपि सन्देहः, तद् व्यापारं किं? व्यापारः कः? व्यापारः कः? कार्यकरणसङ्घातस्य कार्यम् अथवा व्यापारः। कार्यकरणसङ्घातस्य व्यापारः को व्यापारः अस्ति? किम् अस्ति कार्यं? कार्यकरणसङ्घातस्य इत्युक्ते, सङ्घात इत्युक्ते अवयवानां समूहः। तत्र एकैकस्य अवयवस्य कार्यमुच्यते। अत्र मन्त्रे एकैक अवयवस्य कार्यम्, एतत् कार्यं कथं कृतम्, एतत् कार्यं कथं कृतं, मद्विना एतत् कार्यं कथं भवति इति। अत्र यदि वाचा अभिव्याहरणं, मन्त्रं पठामि, पश्य। वाचा अभिव्याहरणं, प्राणेन अभिप्राणनं, चक्षुषा दर्शनं, श्रोत्रेण श्रवणं, वाचा स्पर्शनं, मनसा ध्यानं। तदहं शब्दं विभक्तिं विपरिणम्य अहं पठामि। अपानेन अभिपाननं, मन्त्रं पठामि साक्षादेव। शिश्नेन विसर्जनम्, एतत् सर्वं मद्विना कथं चलति? अत कोऽहम् इत्युक्ते अत्र प्रश्नः, यदि एतत् स्वयं कर्तुं शक्नोति किं मम प्रयोजनम् इति शब्दार्थः। किन्तु तत्र किञ्चित् तात्पर्यं मद्विना कथं कर्तुं शक्नोति इत्यर्थः। अत्र पश्य,
अस्माकं शरीरं पश्य। यदि मम चक्षुः द्रष्टुं शक्नोति, यदि चक्षुरेव द्रष्टुं शक्नोति, मम किं प्रयोजनं? यदि मम चक्षुरेव स्वयं द्रष्टुं शक्नोति, मम किं प्रयोजनं? यदि मम हस्तं स्वयमेव गृह्णाति, यदि मम पादः स्वयमेव चलति, अहं किमर्थोऽस्मि? मम अवस्थानस्य प्रयोजनं किम्? अस्य अर्थः मद्विना तच्चरितुं न शक्नोति। हस्तः ग्रहीतुं न शक्नोति, चक्षुः द्रष्टुं न शक्नोति, पादः चलितुं न शक्नोति मद्विना इत्युक्ते जीवेन विना, आत्मना विना देहेन्द्रियसङ्घातान्तर्गत अवयवाः मद्विना चलितुं कार्यं कर्तुं व्यापारं कर्तुं न शक्नुवन्ति। अत्र वाक्यप्रयोगः एवमस्ति, यदि पादः चलितुं शक्नोति मम प्रयोजनं किम्? कोऽहमत्र? अस्य तात्पर्यं मद्विना ते चलितुं न शक्नुतः। एतद् व्यापारं सङ्घातस्य यद् सङ्घातस्थयो व्यापारः अस्ति, सङ्घातस्य यो विविधः व्यापारः अस्ति, अयं विविधव्यापारः चलितुं न शक्नोति मया विना चलितुं न शक्नोति इति। अतएव यदि वाचा अभिव्याहृतम् इत्यादि मन्त्रेण उक्तं। मन्त्रेण किमुक्तम्? अस्य भाष्यकारः ब्रूते, भाष्यकारः तं मन्त्रस्य तात्पर्यं किञ्चित् अन्यत् तात्पर्यं करोति। तेषां व्यापारम् एतदस्ति, एतद् व्यापारं अन्ते अयं व्यापारः अस्ति, अयं सर्वोपि व्यापारः मद्विना न चलति इत्यर्थः। अत्र शब्दार्थः एवमस्ति। विविध इन्द्रियाणां विविध अवयवानाम् अयं व्यापारः यदि स्वयमेव चलति, मम प्रयोजनं किम् इति साक्षात् वाक्यं। तस्य तात्पर्यं मम प्रयोजनं कित्युक्ते मद्विना कथं कर्तुं व्यापारं कर्तुं शक्नुवन्ति? न शक्नुवन्ति इति अन्ततो तात्पर्यं। यदि स्वयमेव व्यापारं कर्तुं शक्नुवन्ति, तद् मम प्रयोजनं नास्ति। अस्य तात्पर्यम् एतत्तु साक्षात् वचनार्थम्, एतत् वाच्यार्थं, किन्तु तात्पर्यार्थं कथं स्वयमेव कर्तुं शक्नुवन्ति, मम प्रयोजनं किम् इत्यस्य अर्थः मद्विना ते न कर्तुं शक्नुवन्ति इत्येव अर्थः। यदि वाचा अभिव्याहृतम् इत्यादि केवलमेव वाग्व्यवहरणादि तन्निरर्थकं, मद्विना तन्निरर्थकं। मद्विना चक्षुः कस्मै प्रयोजनाय पश्यति? किं फलाय पश्यति? चक्षुः पश्यति। किमर्थं पश्यति? आत्मनः उपयोगाय, आत्मनः ज्ञानाय एव पश्यति। तद् आत्मनः एव उपयोगः। दर्शनं कस्य उपयोगाय? आत्मनः उपयोगाय। हस्तः गृह्णाति कस्य? हस्तार्थं गृह्णाति किं? हस्तं गृहीत्वा किं करोति? हस्तः पुस्तकं गृहीत्वा किं करोति? चक्षुः रूपं दृष्ट्वा किं करोति? रूपेण न तस्य किमपि प्रयोजनं। चक्षुषः न किमपि प्रयोजनं। चक्षुः गृह्णाति चेत् कस्य प्रयोजनाय गृह्णाति? आत्मनः प्रयोजनाय। अन्तःस्थितस्य देहेन्द्रियादीनाम् अन्तः स्वामित्वेन स्थितस्य चैतन्य आत्मनः, जीवः चैतन्यात्मा अस्ति। चैतन्यात्मनः प्रयोजनायैव इन्द्रियाणि कार्यं कुर्वन्ति स्वस्वकार्यम्। अत एव ते परार्थाः, ते इन्द्रियादयः परार्थाः। आत्मैव स्वार्थं जीवति। स्वार्थम् इत्युक्ते आत्मार्थं जीवति। आत्मा एकः एव स्वतन्त्रः आत्मार्थं जीवति। अन्ये सर्वे परार्थाः जीवन्ति। आत्मा यथा रथं गच्छति, रथः किमर्थं गच्छति? रथस्वाम्यर्थं गच्छति। रथस्वामिनः अभावे रथं कस्मै उपयोजनाय गच्छति? गृहं कस्मै प्रयोजनाय तत्र भवति? गृहं स्वामिनः प्रयोजनाय, रथं रथस्वामिनः प्रयोजनाय, देहः देहस्वामिनः प्रयोजनाय। देहस्वामी एव स्वतन्त्रः इत्युक्ते यो स्वयं प्रयोजनाभिलाषी
ಪ್ರಯೋಜನವಾನ್ ಇತ್ಯರ್ಥಃ. ಸ್ವಾರ್ಥಃ ಸ್ವತಂತ್ರಃ ಇತ್ಯುಕ್ತೆ ಪ್ರಯೋಜನವಾನ್. ಇಂದ್ರಿಯಾದೀನಾಂ ಪ್ರಯೋಜನಂ ನಾಸ್ತಿ. ಸಿ ಅನ್ನಂ ಪಚಿತ್ವಾ ಪಾತ್ರೆ ಸ್ಥಾಪ್ಯತೆ, ಭಾಜನೆ ಸ್ಥಾಪ್ಯತೆ. ಭಾಜನಂ ಕಿಂ ಕರೋತಿ? ಕ್ಷೀರಂ ವಾ ಭಾಜನೆ ಸ್ಥಾಪಿತಂ ಕ್ಷೀರಂ ಕಿಂ ಕರೋತಿ? ಸ್ವಯಂ ಪಿಬತಿ ಕಿಂ? ಭಾಜನಂ ಸ್ವಯಂ ಪಿಬತಿ ಕಿಂ? ಭಾಜನಂ ಪಾತುಂ ನ ಶಕ್ನೋತಿ. ತತ್ ಪಾತ್ರಸಹಾಯೇನ ಪಾತ್ರೆ ಕ್ಷೀರಂ ಪೂರಯಿತ್ವಾ ತಸ್ಯ ಸ್ವಾಮಿ ಪಿಬತಿ. ಪಾನಸಮರ್ಥಃ ಭೋಕ್ತಾ ಜೀವಃ ಏವ ಭೋಕ್ತಾ. ಇಂದ್ರಿಯಾದಯೋ ಭೋಕ್ತಾರೋ ನ ಭವಂತಿ. ಸಂಘಾತಸ್ಯ ಭೋಕ್ತೃತ್ವಂ ನಾಸ್ತಿ. ಸಂಘಾತಸ್ವಾಮಿನಃ ಏವ ಭೋಕ್ತೃತ್ವಮಸ್ತಿ. ಅತಏವ ಸಂಘಾತಸ್ವಾಮಿ ಭೋಗಸಾಧನಮೇವ ಏತತ್. ದೇಹೇಂದ್ರಿಯಾದಿ ಸಂಘಾತಃ ಭೋಗಸಾಧನಮೇವ ಕರ್ಮಸಾಧನಂಚ. ಭೋಗಸಾಧನಂ ಕರ್ಮಸಾಧನಂ. ಕಸ್ಯ ಕರ್ಮಣಃ? ಜೀವಸ್ಯೈವ. ಜೀವಸ್ಯ ಕರ್ಮಣಃ ಸಾಧನಂ ಜೀವಸ್ಯ ಭೋಗಸಾಧನಂ. ಅತಏವ ಸಂಘಾತಾನಾಂ ಪರಾರ್ಥತ್ವಾತ್. ಸಂಘಾತಸ್ಯ ಪರಾರ್ಥತ್ವಂ ಪೂರ್ವಮೇವ ಉಕ್ತಮಿತಿ ಭಾತಿ. ಉಕ್ತಂ ಕಿಂ? ಉಕ್ತಂ ಚೇತ್ ಅಗ್ರೆ ಗಚ್ಚಾಮಿ, ನೋ ಚೇತ್ ಕಿಂಚಿತ್ ವಿಸ್ತರೇಣ ವಕ್ತವ್ಯಂ. ವಿಸ್ತರೇಣಾಪಿ ಉಕ್ತಮೇವ ಅಧುನಾಪಿ. ಯದಿ ವಾಚಾ ಅಭಿವ್ಯಾಹೃತಂ. ವಾಚಾ ಅಭಿವ್ಯಾಹೃತಂ ಇತ್ಯುಕ್ತೆ ವಾಗೇವ ಮದ್ವಿನಾ ಸ್ವಯಂ ವ್ಯಾಹರ್ತುಂ ಶಕ್ನೋತಿ. ಆತ್ಮನಃ ಪ್ರಯೋಜನಮಪಿ ವ್ಯಾಹರಣೇನ ಕಿಂ ಸಾಧಯತಿ? ವ್ಯಾಹರಣಮಿತ್ಯುಕ್ತೆ ಮುಖೇನ ಕಥನಂ. ಶಬ್ದೋಚ್ಚಾರಣೇನ ಕಿಂ ಸಾಧಯತಿ? ಯದಿ ಸ್ವಯಮೇವ ಸಾಧಯತಿ ಮಮ ಕಿಂ ಪ್ರಯೋಜನಂ, ಮಯಾ ಕಿಂ ಪ್ರಯೋಜನಂ ಇತಿ. ವಾಚಾಭಿವ್ಯಾಹೃತಂ ಇತ್ಯಾದಿ. ಕೇವಲಮೇವ ವಾಗ್ವ್ಯವಹರಣಾದಿ ತತ್ ನಿರರ್ಥಕಂ ನ ಕಂತಜನ ಭವೇತ್. ತತ್ ನಿರರ್ಥಕಂ ನ ಕದಾಪಿ ಭವೇತ್. ಸಿ ವಾಚಃ ವ್ಯವಹಾರಃ ವಾಗಾದೀನಾಂ ವ್ಯವಹಾರಾದಿ ಕರ್ಮ ವ್ಯಾಹರಣಾದಿ ಕರ್ಮ. ವಾಗಾದೀನಾಂ ಇಂದ್ರಿಯಾಣಾಂ ವ್ಯಾಹರಣಾದೀನಿ ಕಾರ್ಯಾಣಿ ನಿರರ್ಥಕಂ ನ ಕದಾಚಿತ್ ಭವತಿ. ಕಸ್ಯಚಿತ್ ಪ್ರಯೋಜನಾಯೈವ ಭವತಿ, ನಿಷ್ಪ್ರಯೋಜನಂ ನ ಭವತಿ ಇತ್ಯರ್ಥಃ. ಚಕ್ಷುಃ ನಿಷ್ಪ್ರಯೋಜನಂ ನ ಪಶ್ಯತಿ, ಕಸ್ಯಚಿತ್ ಪ್ರಯೋಜನಾಯ ಪಶ್ಯತಿ. ನಿಷ್ಪ್ರಯೋಜನಂ ಕಥಾ ನಿಷ್ಪ್ರಯೋಜನಮಿತ್ಯುಕ್ತೆ ಸ್ವಾಮಿನಾ ವಿನಾ ನ ಕದಾಚಿತ್ ಭವತಿ ಇತ್ಯರ್ಥಃ. ಪ್ರಯೋಜನಂ ಕಃ? ಪ್ರಯೋಜನಾಭಿಲಾಷಿ ಏವ ಅತ್ರ ತಿಷ್ಠತಿ. ನಿರರ್ಥಕಂ ನ ಕಥಂಚನ ಭವೇದಿತ್ಯುಕ್ತೆ ನಿಷ್ಪ್ರಯೋಜನಂ ನ ಕದಾಚಿತ್ ಭವತಿ, ಸಪ್ರಯೋಜನಮೇವ ಭವತಿ ಇತ್ಯರ್ಥಃ. ಸಪ್ರಯೋಜನಂ ಭವತಿ ಇತ್ಯುಕ್ತೆ ತಸ್ಯ ಪ್ರಯೋಜನಾಭಿಲಾಷಿ ಅಸ್ತಿ ಇತ್ಯರ್ಥಃ. ತಸ್ಯ ಪ್ರಯೋಜನಾಭಿಲಾಷಿ ಅಸ್ತಿ. ಕಃ? ಜೀವಃ ಅಸ್ತಿ. ತಸ್ಯ ಪ್ರಯೋಜನಾಭಿಲಾಷಿ ಜೀವಃ ಅಸ್ತಿ. ಯದಿ ವಾಚಾ ಅಭಿವ್ಯಾಹೃತಂ ಇತ್ಯಾದಿ ಕೇವಲಮೇವ ವಾಗ್ವ್ಯವಹರಣಾದಿ ತನ್ನಿರರ್ಥಕಂ ನ ಕಥಂಚನ. ವಾಗ್ವ್ಯವಹರಣಮಾ ವಾಗ್ವ್ಯಾಹರಣಮಾ ತತ್ರ ದೋಷಃ ಇತಿ ಭಾತಿ. 51. ವ್ಯವಹರಣಾದಿ ಇತ್ಯುಕ್ತಂ ವಾಗ್ವ್ಯವಹರಣಾದಿ ವ್ಯಾಹರಣಾದಿ ಭವೇತ್. ವಾಗ್ವ್ಯವಹರಣಾದಿ ತಪ್ಪಾಗ್ತದಪ್ಪ. ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ಕಥನಮಪ್ಪ, ಹೇಳುವುದು. ವಾಗ್ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ವಾಚಾ ಕಥನಂ. ಕೇವಲಮೇವ ವಾಗ್ ವ್ಯವಹರಣಾದಿ ಸ್ವಾಮೀಜಿ ಹಾಗೆ ಬರ್ಕೊಂಡರು. ಅದು ಬೈ ಮಿಸ್ಟೇಕು ಆಗಬಹುದು ಅನಿಸುತ್ತದೆ. ವಾಗ್ವ್ಯವಹರಣಾದಿ ವಾಗ್ವ್ಯಾಹರಣಂ ಅಂದರೆ ಹೊಂದುತ್ತದೆ. ಯಾಕಂದರೆ ಅಭಿವ್ಯಾಹೃತಂ ಎಂದು ಮೇಲೆ ಹೇಳಿದ್ದಾರಲ್ಲ, ಅಭಿವ್ಯಾಹೃತಂ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ವ್ಯಾಹರಣಂ ಇತಿ ಭವೇತ್. ವ್ಯಾಹೃತಂ ಇತ್ಯುಕ್ತೆ ವ್ಯಾಹರಣಂ. ವ್ಯಾಹರಣಂ ಅಂದರೆ ಬಾಯಿದಿಂದ ಹೇಳುವುದು, ಮುಖೇನ ಕಥನಂ. ವ್ಯವಹಾರ ಇತ್ಯುಕ್ತೆ ಸಾಮಾನ್ಯ ಕ್ರಿಯಾ ಸರ್ವೇಷಾಂ ಭವತಿ. ಓಕೆ, ಅದತ್ತ ಸಿ ವಾಚಾ ಕಥನಮಪಿ ವ್ಯವಹಾರ ಏವ. ವಾಚಾ ಕಥನಮಪಿ ವಾಗ್ವ್ಯಾಪಾರೋ ವಾ ಭವೇತ್. ಇಲ್ಲಿ ವ್ಯವಹರಣಂ ಅಪೇಕ್ಷೆಯ ವ್ಯಾಪಾರ, ವಾಗ್ವ್ಯಾಪಾರ ವಾಗ್ವ್ಯಾಹರಣಂ ವಾ ಭವೇತ್. ವ್ಯಾಹರಣಂ ಅಂದರೆ ಹೇಳುವುದು, ವ್ಯಾಪಾರ ಅಂದರೆ ಫಂಕ್ಷನ್. ವಾಗ್ವ್ಯಾಪಾರ ಅಥವಾ ವಾಗ್ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ಹೇಳುವುದು,
वाग् व्यापार इत्युक्ते फंक्षनिंग इदु व्यवहरणम् इत्युक्ते इट इज आल्सो फंक्षन बट इट्स टू ब्राड आगिबिड्तदे अति अति सामान्यो भवति ब्राड इत्युक्ते सामान्यो भवति अस्तु सामान्यं भवेत् भाषाकारेणैव तथा प्रयुक्तो भवेत् अस्तु नाम तत् निरर्थकं न कथञ्चन भवेत् बलिस्तुत्यादिवत् बलिस्तुत्यादिवत् बलि स्तुति इत्युक्ते स्तोत्रं यथा ग्रामजनाः अथवा पुरजनाः स्वामिनां कृते कार्यं कुर्वन्ति स्वामिने बलिं ददाति स्तुतिं च कुर्वन्ति बलिं च ददति बलिं ददति के पुरवासिनः कार्यकर्तारः अधिकारिणः पुरस्वामिने बलिं ददति स्तोत्रं च कुर्वन्ति पौरवन्द्यादिभिः पौराः बलिं ददति सी पूर्वकाले यते पुरवासिनः पुरस्वामिने किमुच्यते तत् टैक्स ददति खलु तदेव बलिदानम् इत्युक्ते टैक्स प्रदानं टैक्स इति किमुच्यते करं दीयते करं न केवलं करं किमपि अन्यं नाम अस्ति नाम न स्मरामि सो करं ददति सो पौराः ददति स्तोत्रं के कुर्वन्ति वन्द्यादयः वन्दिनः जानासि सो वन्द्यादिभिः पौरवन्द्यादिभिः बलिस्तुत्यादिकं तत्र पश्य बलिस्तुत्यादिवत् पौरवन्द्यादिभिः तेनैव क्रमेण पश्यत् पौरैः बलिर्दीयते वन्द्यादिभिः स्तोत्रं क्रियते एवं स्तोत्रादिभिः बलिस्तुत्यादिवत् प्रयुज्यमानम् इति क्रियमाणं बलिस्तुत्यादयः पौरवन्द्यादिभिः क्रियमाणं तत्सर्वं किमर्थं भवति आत्मने यथा स्वामिं विना वन्दी स्तोत्रं करोति किम् स्वामिनं विना स्तोत्रं न कर्तुं शक्नोति स्वामिनं विना पुरजनाः पुरस्य कार्यकर्तारः बलिं कस्मै ददति एवं बलिदानमेव तेषां कर्म चक्षुः किं करोति रूपम् आनीय बलिं ददाति रूपं पश्यति इत्युक्ते कोऽर्थः रूपज्ञानम् आनीय स्वामिने ददाति श्रोत्रं किं करोति शब्दज्ञानम् आनीय स्वामिने ददाति हस्तं किं करोति पदार्थं गृहीत्वा स्वामिने ददाति पादः किं करोति स्वाम्यर्थं चलति एवं सर्वाणि अपि इन्द्रियाणि स्वकार्यं कुर्वन्ति तत्तत् कार्यं स्वस्वकार्यं कुर्वन्ति किमर्थं स्वामिनः प्रयोजनायैव कुर्वन्ति तदेव बलिदानं नाम स्वामिनः प्रयोजनाय यत् कार्यं कुर्वन्ति तदेव बलिदानम् इत्युक्ते को अर्थः चक्षुः बलिं ददाति किं रूपबलिं ददाति रूपज्ञानं ददाति तदेव बलिदानं स्वकार्यकरणमेव बलिदानं सेवाकरणमेव बलिदानं स्वसेवा इन्द्रियस्य सेवा कस्मै स्वामिने एव भवति एवं स्वाम्यर्थं सेवां करोति स्वामिनां विना सेवा कस्मै करोति आत्मने करोति आत्मने कर्तुं न शक्नोति अन्नं पच्यते चेत् किमर्थं पच्यते यदि कश्चन अत्ता भवेत् अत्ता इत्युक्ते अशिता अत्ता जानासि कश्चन अत्ता भवेत् अशिता भवेत् तदर्थमेव अन्नभक्षकायैव अन्नं क्रियते भक्षः एव नास्ति किमर्थम् अन्नं तत्र यन्त्रः अस्ति यन्त्रः स्वयं करोति किम् अन्नं कश्चन गृहस्वामी वा अतिथि वा कश्चन आगच्छति अन्नभक्षणाय तदर्थम् अन्नं क्रियते अथवा अन्नं स्वयं भवति किम् स्वयं न भवति कस्मैश्चित् प्रयोजनायैव क्रियते स्वाम्यर्थं सतु एवं प्रयुज्यमानम् एतत् यथा बलिदानं स्तोत्रपठनं स्तोत्रकरणम् एतत् सर्वं स्वाम्यर्थं यथा भवति स्वामिनं विना एतानि कार्याणि न भवन्ति स्वामिनमन्तरेण असत्येव स्वामिनमन्तरेण इति उक्तं भाष्ये असत्येव स्वामिनः इति प्रकोष्ठे उक्तं मया लिखितम् इति भाति
ओहो ओहो स्पष्टार्थं कदाचित् भाष्यकारः ब्रूते स्वामिनमन्तरेण इत्युक्ते असत्येव स्वामिनि करेक्ट अनावश्यक ಏಕೆ ಸಿ असत्येव स्वामिनि स्वामिनमन्तरेण निरर्थकं भवेत् इति तेन योजनीयम् अत्र भाष्यकाररದು क्लिष्टान्वयः तत् निरर्थकं न कथञ्चन भवेत् असत्येव स्वामिनि यथा बलिस्तुत्यादि ओहो तद्वत् तद्वतिति ಇದು प्रश्नचिह्नं किमर्थम् उक्तम् इत्युक्ते असत्येव स्वामिनीति भवेत् असत्येव स्वामिनि तस्यैव स्पष्टार्थम् उक्तम् इति भाति स्वामिनम् अन्तरेण इत्युक्ते असत्येव स्वामिनि इति स्पष्टम् अथवा केनचित् लेखकप्रमादाद्वा लिखितं भवेत् किन्तु स्पष्टार्थम् अन्यदपि वाक्यं लिखितं चेत् न दोषाय किन्तु दोषः तत्र नास्ति तत् स्पष्टार्थं लिखितमिति वक्तुं शक्यते किन्तु तद्वदिति अनपेक्षितं भाति कुतः बलिस्तुत्यादिवत् इति वत् इति पूर्वमेव उक्तं तत्र वत् इत्युक्त्वा पुनः तद्वत् इति कथनम् अनपेक्षितं तत्र तद्वत् इति लेखितव्यं चेत् उपादेयं चेत् उपादानम् इति स्वीकरणं तद्वदिति स्वीकर्तव्यं चेत् बलिस्तुत्यादि एवमेव वक्तव्यं वत् इति अनपेक्षितं तत्र वत् वत् इति द्विधा भवति वत् वत् इति द्विः आयाति द्विधा न द्विः द्विधा इत्युक्ते टु डिविजन् आगुತ್ತದೆ द्विः आयाति सी बलिस्तुत्यादि पौरवन्द्यादिभिः प्रयुज्यमानं तत्र वत् शब्दो न भवेत् तत्र वदन्तो भवति चेत् अत्र तद्वत् अनपेक्षितम् स्पष्टार्थं बालानां स्पष्टार्थं तत्र बलिस्तुत्यादि एवमेव वक्तव्यं वत् शब्दः अनपेक्षितः तत्र बलिस्तुत्यादि पौरवन्द्यादिभिः प्रयुज्यमानं स्वाम्यर्थं सत् स्वामिनमन्तरेण असत्येव स्वामिनि न कथञ्चन भवेदिति तत् निरर्थकं न कथञ्चन भवेत् तेन योजनीयम् ಅಲ್ಲಿ ಸಿ ನ ಕಥಂಚನ ಭವೇದ್ ಅನಂತರಂ ಅಲ್ಪವಿರಾಮೋ ಅಸ್ತಿ ಮಯಾ ಅಲ್ಪವಿರಾಮೋ ಸ್ಥಾಪಿತಃ ಶ್ರೀಚರಣೈರಪಿ ಅಲ್ಪವಿರಾಮಃ ಏವ ಕೃತಃ ಕಿಂ ಅಸ್ತು ಅಲ್ಪವಿರಾಮ ಅಪೇಕ್ಷೆಯ ತತ್ರ ದೀರ್ಘರೇಖಾ ಭವೇತ್ ದೀರ್ಘರೇಖಾಯಾः ತಾತ್ಪರ್ಯಂ ಇದಂ ವಾಕ್ಯಂ ಅತ್ರ ವಿಚ್ಛಿನ್ನಂ ಭವತಿ ಮಧ್ಯೆ ಕಿಮಪಿ ಅನ್ಯದಾಯಾತಿ ಓ ಸಮಯೋ ಜಾತಃ ಸಾರಿ ಓಕೆ ಅನಂತರಂ ಓಕೆ ಅನೇನ समापयामि अत्र ऊर्ध्वरेखा दीर्घरेखा लिखिता चेत् तस्य अर्थः अत्र वाक्यं विच्छिन्नं भवति अनन्तरं पुनरपि दीर्घरेखा लेखितव्या पुनरपि कुत्र तद्वत् इति तद्वत् अनन्तरं पुनर्लेख तेन किं भवति नो पुनर्लेखं तत्र न प्रयुज्यमानं साम्यर्थं सत् तत्र साम्यर्थं सत् अनन्तरं रेखा चेत् लिखिता चेत् तत्र न कथञ्चन भवेत् स्वामिनमन्तरेण इति तद् योजयितुं शक्यते ओके अस्तु समयो जातः श्वो वक्ष्यामि एतद् वाक्यं पुनरपि दिस् पंक्चुवेशन् देर् इस् अ वेरी ब्यूटिफुल ऐडिया तत् दीर्घरेखा भवेत् दीर्घरेखा यदि मया लिख्यते एते DTP कर्तारः नावगच्छन्ति तद् वाक्यं योजयन्ति ಅದು ಏನೇನೋ ಮಾಡಿಬಿಟ್ಟು ಅರ್ಥವಾಗದಂತೆ ಮಾಡ್ತಾರೆ ಈ ದೀರ್ಘರೇಖಾದು ಮೀನಿಂಗ್ ಇವರಿಗೆ ಯಾರಿಗೂ ಅರ್ಥವಾಗ್ತಾ ಇಲ್ಲ ಪಂಕ್ಚುವೇಶನ್ ಗೊತ್ತಿಲ್ಲದವರು DTP ಜನರು ಆಗ್ತಾ ಇದ್ದಾರೆ DTP ಫೆಲೋಸ್ ಫಸ್ಟ್ ಪಂಕ್ಚುವೇಶನ್ ಕಲಿಯಬೇಕು ನಾನು ಹೇಳಿಕೊಡ್ತೀನಿ ಏತತ್ ಸಮಾಪ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ